ॐ वक्रतुंड महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारंभं करिष्यामि सिद्धिर्भवतु मे सदा। मन्नाथ श्री जगन्नाथो मद्गुरु श्री जगद्गुरुः ममात्मा सर्वभूतात्मा तस्मै श्री गुरवे नमः। ओम शांति शांति शांतिः। भवन्तः सर्वे जानन्ति वा न इति अहं न जानामि। अधुना कोयम्बतूर् नगरे संस्कृतभारत्याः अखिल भारत सम्मेलनं प्रचलति। अखिल भारत सम्मेलनं नाम आभारतम् इत्युक्ते भारते सर्वेषु प्रदेशेषु ये संस्कृतभारत्याः कार्यकर्तारः सन्ति ते सर्वे अपि एकत्र कोयम्बतूर् नगरे सम्मिलिताः सन्ति। तर्हि तत्र अधिवेशनं वार्षिकम् अधिवेशनं प्रचलति। अतः तत्र मम मित्रमपि अस्ति। अहं तं पृष्टवान् कति जनाः तत्र आगताः इति। सः वदति तत्र 300 जनाः सन्ति इति। तर्हि महान् सन्तोषः एव। कदाचित् अस्माकं भारतदेशे केवलं मन्दिरेषु पूजामण्डपेषु संस्कृतस्य श्रवणं भवति स्म, किन्तु अधुना सहस्राधिकाः जनाः संस्कृतं प्रति प्रीतिवन्तः प्रीतियुक्ताः श्रद्धावन्तः सन्ति। सरलसंस्कृतं भाषितुं शक्नुवन्ति। पुनश्च ते सर्वे अपि गृहात् दूरं गत्वा कोयम्बतूर् नगरे सम्मिलिताः इत्येव महान् विचारः अस्ति। अतः अद्य अस्माकम् एतदेव आनन्दस्य विषयः अस्ति। अस्तु, तर्हि अद्य वयं किं कुर्मः इति अहं चिन्तयन् आसम्। भवतां सर्वेषामपि अभ्यासकार्याणि तदा तदा पश्यामि। तत्र मम एवं चिन्तनम् अभवत् यत् संस्कृतस्य पठनं भवन्तः कुर्वन्ति एव प्रवेशस्तरे परिचयस्तरे, किन्तु केवलम् अद्यावधि केवलं पाठ्यक्रमपुस्तकानि एव भवन्तः पठन्ति। पाठ्यक्रमात् भिन्नानि पुस्तकानि भवन्तः प्रायः न पठन्ति, पुनश्च अवसरमपि न प्राप्नुवन्ति। अतः अहं चिन्तितवान् अद्य वयं कथापुस्तकं स्वीकृत्य तत्र पर्यायशः तस्य पठनं कुर्मः इति। अतः अहम् आदौ मम दृश्यपटलं प्रदर्शयामि। अद्य पठनस्य अभ्यासः भवतु। पंचतंत्र इत्यस्ति। एतत्तु किञ्चित् कष्टमेव। पुरुषपरीक्षा कथावल्लरी इत्यस्ति। एतत् सम्यक् वा? कथावल्लरी बुक् उत्तमः धर्मः। पश्यामः। अत्र प्रायः प्रिण्ट् तावत् सम्यक् नास्ति, तथापि भवन्तः पठितुं शक्नुवन्ति इति अहं चिन्तयामि। अस्य पुस्तकस्य नाम अस्ति कथावल्लरी इति। डॉक्टर के.वी. रामकृष्ण आचार्यः अस्य ग्रन्थस्य सम्पादकः नाम ग्रन्थं सम्पादितवान् इति। ग्रन्थं न रचितवान्, स्वयं न रचितवान्। तत्र नैकाः कथाः तेन दृष्टाः, ताः कथाः एकत्र सङ्गृहीताः। तर्हि अत्र सत्यमेव जयते इति अत्र विद्यमाना प्रथमा कथा। कः पठितुमिति अत्र?
कः सिद्धः अस्ति भगिनी महोदय यः कोऽपि पठितुम् इच्छति? अहं पठामि महोदय। अस्तु, आदौ अपर्णा भगिनी, तदनन्तरं रूपालक्ष्मी भगिनी। अस्तु, इदानीं परिच्छेदं पठित्वा तस्य अवगमनं प्राप्य अग्रे गच्छामः। अस्तु, अपर्णा भगिनी आरम्भं करोतु। सत्यमेव विजयते। कस्मिंश्चित् दोषः अस्ति, कस्मिंश्चित् इत्येव। कस्मिंश्चित् क्षम्यतां। कस्मिंश्चित् ग्रामे चौर्यमेव जीवनोपाधि कृत्वा कश्चित् युवकः कालक्षेपाय दिवा द्यूतं क्रीडति स्म। वाक्यम् अवगतं चेदेव अग्रे गच्छतु। वाक्यं न अवगतं चेत् ग्रामे चौर्यमेव जीवनोपाधिं कृत्वा। चौर्यमेव महोदय, चौर्यं नाम चोरकार्यं। जीवनोपाधिं कृत्वा कश्चित् युवकः कालक्षेपाय दिवं विद्युत्यां क्रीडति स्म। एकदा कश्चित् महापुरुषः बहून् प्रापञ्चिकान् आध्यात्मिकान् च विषयान् बोधयति स्म। मोक्षप्राप्तिरेव मानव जन्मनो लक्ष्यं। तदर्थं सद्गुणाः सत्प्रवर्तनं च आवश्यकमित्येव सर्वसुबोधकं सुरुचिरम् आध्यात्मिकबोधनं करोति स्म। सर्वे एकवारं सूक्ष्मतया एतानि वाक्यानि मनसि अपि भवन्तः पठन्तु। यत्र कुत्रचित् संशयः, प्रश्नः, क्लेशः अस्ति चेत् अन्म्यूट् कृत्वा पृच्छन्तु। महोदय, आम्, कस्मिंश्चित् किं प्रयोगं किम् अस्ति तत्? उत्तमः प्रश्नः। इदानीं कस्मिन् इति कस्मिन् इत्यस्य कः अर्थः? सप्तमी विभक्तिः। इन् विच् इति अर्थः। इन् विच्, कस्मिन् ग्रामे नाम इन् विच् विलेज् इति। कस्मिन् अत्र वयं यदि चित्, तत्र प्रायः चित् इति अस्ति, तस्य योजनेन तत्र सन्धिकार्यं भवति। अतः कस्मिंश्चित्, तत्र अनुस्वारः अपि श्रूयते, शकारः अपि श्रूयते। कस्मिंश्चित्, पुनः तकारस्य दकारः भवति। एतत् सर्वं सन्धिकार्यं। यदि वयं चित् इति पदं योजयामः तदा अर्थः भवति इन् सम्, पुनः ग्रामः, सो इन् सम् विलेज् इति अर्थः भवति। इतोपि एकम् उदाहरणं वदामि। कः प्लस् चित् भवति कश्चित्। कः प्लस् चित् किं भवति? कश्चित्। कः इत्युक्ते हु, किन्तु यदि वयं चित् इति पदं योजयामः, कश्चित् इत्युक्ते संवन् इति अर्थः। इदानीं केन इति पदम् अस्ति। केन इत्यस्य कः अर्थः? बै हूम्। सम्यक्। इदानीं चित् इति पदं योजयामि। केनचित् इत्यस्य बै संवन्। अस्तु। यत्र चित् अथवा चन उभयता चित् इति योजयितुं शक्नुमः, नो चेत् चन इति। कश्चन, कश्चित्, कस्मिंश्चित्, कस्मिंचन, केनचित्, केनचन। तत्र संस्कृतभाषया वक्तव्यं चेत् अनिर्दिष्टं, निर्दिष्टं नाम स्पेसिफैड्, अनिर्दिष्टं नाम अनस्पेसिफैड्। कस्मिंश्चित् ग्रामे, इन् सम् विलेज्, कः ग्रामः इति न ज्ञायते,
ग्रामस्य नाम वयं न जानीमः इन सम विलेज इति भवती एतत् पदं जानाति वा कदा कदा हाँ। आम् कदाचित् कदाचित् नाम कः अर्थः ಯಾವಾಗಲೂ कदा ಯಾವಾಗಲೂ कदा नाम कः अर्थः ಯಾವಾಗ when कदा when कदाचित् इत्यस्य कः अर्थः sometime at some time यावाग्लो At some- इति चित् makes it uncertain चित् makes it variable चित् makes it unspecified चित् or chana either of this we can add when we add it makes it uncertain in some village someone by someone इति अर्थः अस्तु उत्तमः प्रश्नः प्रतिवाक्यं सर्वैः अवगन्तव्यम् each one of you should understand कालक्षेपाय दिवा द्युतं दिवा द्युतं त्रीणि द्यूतं द्यूतं त्रीणि पदानि न दिवा दिवा इत्यस्य अर्थः दिने इति अर्थः दिने नाम डे ड्यूरिंग द डे दिवा इति अव्ययं पदम् अस्ति दिवा अर्थः अस्ति दिनकाले दिने दिवसे इति अर्थः द्यूतं नाम गैम्ब्लिंग द्यूतक्रीडा महाभारते अपि अभवत् किल द्यूतक्रीडा द्यूतं सरि दिने इदानीं सः चोरकार्यं करोति चौर्यकार्यं करोति कदा करोति रात्रिकाले करोति चौर्यं तर्हि दिने एषः किं करोति तस्य किमपि कार्यं नास्ति अस्य युवकस्य अतः कालक्षेपाय टू किल टाइम टू स्पेंड टाइम टू पास टाइम कालस्य क्षेपः कालक्षेपः कालक्षेपाय कालक्षेपार्थं सः दिने किं करोति द्यूतं क्रीडति अस्तु Sir, this prapanchikan, adhyatmikan are both Visheshan and Visheshya? They are both Visheshanam for Vishayan. The Visheshyam padam is Vishayan. So Prapanchikan Vishayan and Adhyatmikan Vishayan. Therefore, there is a cha. So two different types of Vishayaha. Worldly topics and spiritual topics iti artha. Got it. एषः युवकः चोरः किन्तु कदाचित् सः महापुरुषस्य सद्वचनानि श्रुतवान् मोक्षविषये सद्गुणविषये सत्प्रवर्तनविषये एतत् सर्वम् एषः युवकः शृणोति अग्रे किं भवति इति पश्यामः अस्तु रूपालक्ष्मी भगिनी तस्कर sorry तस्कर युवकोऽपि तस्य प्रसंगं श्रोतुं गत्वा सर्वैः सह आसीनः आसीत् अभिभाषणानन्तरं सर्वे श्रोतारः गताः तस्करस्तदा महापुरुषस्य
समीपमेत्य पादयोः पतित्वा स्वामिन् मामपि कृपया तव शिष्येषु अन्यतमम् अङ्गीकुरु इति प्रार्थयत्। वत्स त्वं किं करोषि इत्यपृच्छत् गुरुः। स्वामिन् अहं दिवा द्यूत खेलामि। द्यूतम् इति तत्र अनुस्वारः न दृश्यते। अहं दिवा द्यूतं खेलामि, रात्रौ चौर्यं करोमि इति प्रत्यवदत् चोरः। धिक् धिक् कथमेतादृशं दुर्विनीत शिष्यं स्वीकरवाणि अवश्यं तव प्रवृत्तिः त्यज्या इत्युक्तवान् गुरुः। त्याज्य प्रवृत्तिः त्याज्य इति उक्तवान् गुरुः। सम्यक् पठितम्। सम्पर्कः सम्यक् अस्ति किल? मम ध्वनिः भगिन्याः ध्वनिः सम्यक् श्रूयते किल? श्रूयते महोदय। मध्ये भग्नः भवति चेत्, सम्यक् न भवति चेत् झटिति वदन्तु। इदानीं भवन्तः एकैकं वाक्यं पठन्तु, अवगन्तुं प्रयत्नं कुर्वन्तु। कुत्रापि प्रश्नः अस्ति चेत् पृच्छन्तु। तस्करः इत्युक्ते किं महोदय? तस्करः नाम चोरः, पर्यायपदं, सिनोनिम्, चोरः। Another word for चोरः is तस्करः। किं त्याज्य किम् अस्ति, किमर्थमस्ति त्यज? त्याज्य। इदानीं गुरुः शिष्यः किं प्रार्थयति? अहमपि भवतः शिष्यः भवितुम् इच्छामि इति एषः युवकः प्रार्थनां करोति। तदा गुरुः प्रथमं किं पृच्छति? भवान् किं करोति इति पृच्छति, इत्युक्ते जीवनार्थं। तदा एषः वदति, अहं रात्रिकाले चोरकार्यं करोमि, दिनकाले दिवा अहं द्यूतं क्रीडामि, द्यूतं खेलामि। तर्हि एतद् उचितं नास्ति किल? अतः गुरुः किं वदति? अवश्यं तव प्रवृत्तिः नाम काण्डक्ट् इति, करेण्ट् काण्डक्ट् इत्युक्ते रात्रौ चौर्यं, दिवा द्यूतक्रीडनम्, एषा एव तस्य युवकस्य प्रवृत्तिः, हिस् वे आफ् लीडिङ्ग् लैफ्। त्याज्य मस्ट बी फोरगोन। अवश्यं तव प्रवृत्तिः त्याज्य, your current conduct, your current way of life, pravartanam, pravrittihi has to be foregone. त्याज्य नाम त्यक्तव्यम् इति पदमस्ति किल? त्यजति, त्यक्तव्यं, तद्वदेव त्याज्य। अपरः कश्चन प्रत्ययः, must and should be let gone इति अर्थः। तत्र भगवद्गीतायामपि 16 अध्याये तत्र आसुरी संपत्, दैवी संपत् इति तत्र गुणाः वर्णिताः सन्ति। In the 16th chapter of Bhagavad Gita, Bhagavan Krishna describes good qualities and bad qualities. So somebody asks, why does Bhagavan Krishna do that? So that the first step when we have to walk in the spiritual path is we have to first let go our bad habits, then only we can fill ourselves with good habits. Therefore, he has listed out all the bad habits and good habits so that you can reject the bad and accept the good.
सो अत्रापि एषः गुरुः तदेव वदति फर्स्ट यू लेट गो ऑफ योर बैड हैबिट देन मे बी आई कैन एक्सेप्ट यू इति अर्थः अत्र अस्तु महोदय त्याज्य विच लकार लकारः नास्ति अत्र त्यज् इति धातुः त्यजति इति अस्ति किल त्यज् इति धातुः प्लस कश्चन प्रत्ययः अस्ति प्रायः ण्यत् इति कश्चन प्रत्ययः अहं सम्यक् न स्मरामि तस्य रूपं भवति त्याज्य स्त्रीलिङ्गे त्याज्या इति लकारः क्रियापदं नास्ति नामपदं भवति ओहो अर्थः त्यक्तव्यम् ಅದು ಬಿಡಿಸ್ಕೋಬೇಕು इति अर्थः ಈ ತರ ಪ್ರವರ್ತನೆ ಬಿಡಿಸ್ಕೋಬೇಕು even though it is like it seems to be verb now so now for example पाठः is there no one word this पाठः comes from pat dhatu only so all the words in sanskritam comes from a verb only so pat pathati then what is patah pathati means to read pathati means to read okay, patah is that which is read ಯಾದನ್ನ ನಾವು ಓದ್ತೀವೋ ಅದಕ್ಕೆ ಹೆಸರು ಪಾಠಃ so now patah is a noun no ಹೌದು but it came from pat dhatu only like that. Now for example another example we'll take very good question karoti what is the meaning of karoti ಮಾಡುತ್ತೇನೆ ಮಾಡೋದು now there is a word called karta what is the meaning of karta ಮಾಡೋನು this word karta comes from karoti only kru dhatu plus one pratyaya called trich pratyaya will convert it into karta now karta is noun karoti is a verb okay like that the universe of words in sanskritam all are derived from around 2000 dhatus 2000 dhatus plus 475 approximate pratyayas creates uncountable infinite words in sanskritam this is our magic formula disclosed to us open secret by maharshihi panini Sir, Pratyavadat is replied, is it? Pratyavadat is replied? Very good. Avadat is tell. Pratyavadat means reply. Very good. प्रत्यागच्छत् आगच्छत् प्रत्यागच्छति बन्धनो very good. See, vadati prativadati. Vadati means to tell. Prativadati means to reply. This is lang lakarah avadat. So therefore pratyavadat iti rupam atra. Avadat pratyavadat. Prati plus avadat pratyavadat. Replied. Very good. Reply. Now gachati. Somebody told gachati. So let me write here. 3 words I'll write. गच्छति आगच्छति प्रत्यागच्छति प्रत्यागच्छति what is the difference mitrani gachati means ಹೋಗೋದು ಆಗಚ್ಚತಿ ಬರೋದು ಪ್ರತ್ಯಾಗಚ್ಚತಿ ಹಿಂದಿರುಗಿ ಬರೋದು ಇದ್ದವನು ತಿರುಗಿ ಬಂದನು ತಿರುಗಿ ಬರೋದು Return, sir. ರಿಟರ್ನ್ ವಾಪಸ್ ಬರೋದು ಎಲ್ಲಿಂದ ಹೋಗಿದ್ರು ಅದೇ ಜಾಗಕ್ಕೆ ವಾಪಸ್ ಬರ್ತಾರೆ ಪ್ರತ್ಯಾಗಚ್ಚತಿ ಎಲ್ಲಿಂದ ಹೋಗಿದ್ರು ಅಲ್ಲಿಗೆ ತಿರುಗಿ ಬರೋದು ಆಗಚ್ಚತಿ ಅಂದ್ರೆ ಬರ್ತಾ ಇದಾರೆ ಬಟ್ ವಾಪಸ್ ಬರ್ತಾ ಇದಾರ ಮೊದಲನೇ ಸರಿ ಬರ್ತಾ ಇದಾರ ಹೋಗಿದ್ರು ತಿರುಗಿ ಬರ್ತಾ ಇದಾರೆ ಹೋದರು ತಿರುಗಿ ಬರ್ತಾ ಇದಾರೆ ದಟ್ ಇಸ್ ಪ್ರತ್ಯಾಗಚ್ಚತಿ ವೆರಿ ಗುಡ್ ಕ್ವೆಶ್ಚನ್ ದಿಕ್ ಅಂತ ಯೂಸ್ ಮಾಡೋದು ಏನು ವರ್ಡ್ ಕನ್ನಡದಲ್ಲಿ ಈ ಭಾವ ಇದೆಯಾ
ಆಂಗ್ಲದಲ್ಲಿ ಈ ಭಾವ ಇದೆ. ಅಲಾಸ್ ಅಂತ ಏನೋ ಹೇಳ್ತಾರೆ, ಅದರ ಅರ್ಥ ನನಗೂ ಗೊತ್ತಿಲ್ಲ. ಚೀ ಚೀ ಅಂತ ಹೇಳ್ತೀವಲ್ವಾ? ಇಲ್ಲ ನಾವು ಚಿ ಎಂತ ಕೆಲಸ ಮಾಡ್ತಾ ಇದೀಯಪ್ಪ, ರಾತ್ರಿ ಕಾಲದಲ್ಲಿ ಕಳ್ತನ ಮಾಡ್ತೀಯಂತೆ, ಬೆಳಿಗ್ಗಿನ ಜಾವದಲ್ಲಿ ಇದೇನು ಗ್ಯಾಂಬ್ಲಿಂಗ್ ಕನ್ನಡದಲ್ಲಿ ಪದ ಗೊತ್ತಿಲ್ಲ, ಜೂಜಾಟ ಆಟ ಆಡ್ತಿದ್ದೆ. ಚೀ ಚಿ ಅನ್ನಕ್ಕೆ ಸಂಸ್ಕೃತದಲ್ಲಿ ದಿಕ್ ದಿಕ್. Usually we say ayyo. Ayyo is like Pitying. because of Shraddha, Ayyo has many meanings now. नमः महोदय, दिक् दिक् इति कन्नड शब्दः अस्ति, धिक्कारः इति। धिक्कारविरलि इति काव्यभाषायाम् अस्ति। आम्, तदेव धिक्कारः। ಧಿಕ್ಕಾರ ಮೀನ್ಸ್ ದಟ್ ಓನ್ಲಿ ಚೆನ್ನಾಗಿಲ್ಲ ಅಂತ. ಶೇಮ್ ಶೇಮ್ ಅಂತ ಪಾರ್ಲಿಮೆಂಟ್ ಅಲ್ಲಿ ಶೇಮ್ ಅಂತ ಕಿರ್ಚ್ಕೊಂತಾರೆ. ಧಿಕ್ ಧಿಕ್ ಅಂತ ಸಭೆಗಳಲ್ಲಿ, ವಿದ್ವತ್ ಸಭೆಗಳಲ್ಲಿ. ಇವತ್ ಬೆಂಗಳೂರಲ್ಲಿ ಅಖಿಲ ಭಾರತೀಯ ಒಂದ್ ಸಮ್ಮೇಳನ ನಡೆದಿತ್ತು ಬೆಂಗಳೂರಲ್ಲಿ, ಒಂದ್ ತಿಂಗಳ ಮುಂಚೆ. ಎಲ್ಲಾ ಮಠಗಳಿಂದನೂ ಪ್ರತಿನಿಧಿರು ಅಲ್ಲಿ ಸೇರಿದ್ರು. ಸಮ್ಮೇಳನದ ಹೆಸರು ಮರ್ತು ಬಿಟ್ಟಿದ್ದೀನಿ. ಆವಾಗ ನಾರ್ತ್ ಇಂಡಿಯಾದಲ್ಲಿ ರಾಮಭದ್ರಾಚಾರ್ಯ ಅಂತ ಒಬ್ರು ಮಹಾ ಪಂಡಿತರು ಗುರುಗಳಿದಾರಲ್ವಾ, ಈಸ್ ಬ್ಲೈಂಡ್ ಬೋತ್ ಐಸ್. ರಾಮಭದ್ರಾಚಾರ್ಯ ಕೇಳಿರ್ಬೋದು, ನೋಡಿರ್ಬೋದು. ಅಯೋಧ್ಯ ಮಂದಿರ ಅದು ನ್ಯಾಯಾಲಯದಲ್ಲಿ ನಡೀತಿರ್ಬೇಕಾದ್ರೂ ಅವರು ಹೋಗಿ ಅಲ್ಲಿ ಪ್ರಮಾಣ ಎಲ್ಲ ಹೇಳ್ತಾರೆ. ಅವ್ರಿಗೊಂದು ಅವಾರ್ಡ್ ಕೊಟ್ರಲ್ಲ? ಅವಾರ್ಡ್ ಕೊಟ್ಟಿದ್ದಾರೆ, ಹೌದು. ಪ್ರೆಸಿಡೆಂಟ್ ಕೈಯಿಂದನೂ ಅವಾರ್ಡ್ ಬಂದಿದೆ. ಅವ್ರಿಗೆ ಮಾತನಾಡಕ್ಕೆ ಅವಕಾಶ ಕಲ್ಪಿಸಿದ್ರು ಆರ್ಗನೈಸರ್ಸ್. ಆ ಕಂಪ್ಲೀಟ್ ಪ್ರೊಸೀಡಿಂಗ್ಸ್ ನಡೆದಿದ್ದು ಆಂಗ್ಲ ಭಾಷೆದಲ್ಲಿ. ಜಾಗ ಬೆಂಗಳೂರು. ಅಟೆಂಡೀಸ್ ಆಫ್ ದ ಕಾನ್ಫರೆನ್ಸ್ ಬಂದು ಎಲ್ಲಾ ಮಠಗಳಲ್ಲೂ ಎಲ್ಲಾ ಸಂಪ್ರದಾಯ, ಶೈವ ವೈಷ್ಣವ, ಒಂದು ಕಾಮನ್ ಅಪ್ರೋಚ್ ಟು ಹಿಂದೂಯಿಸಂ ಇರಬೇಕು ಅಂತ ಏನೋ ಒಂದು ಉದ್ದೇಶದಿಂದ ಅದರದ ಆಯೋಜನೆ ಮಾಡಿದ್ರು. ಅವಾಗ ರಾಮಭದ್ರಾಚಾರ್ಯರ್ಗೆ ಅವಕಾಶ ಮಾಡಿಕೊಟ್ರು ಮಾತನಾಡಕ್ಕೆ. ಅವ್ರು ಹೇಳಿದ್ರು, ನಾವೆಲ್ಲ ಹಿಂದೂಗಳು ಇಲ್ಲಿ ಒಂದು ಜಾಗದಲ್ಲಿ ಸೇರಿ, ನಾವೆಲ್ಲ ಮಠಾಧಿಪತಿಗಳು, ಗುರುಗಳು, ನಮ್ಮ ವೇದ ರಕ್ಷಣಕ್ಕಾಗಿ ನಾವು ಜೀವನವನ್ನು ತ್ಯಾಗ ಮಾಡಿ ನಡ್ಸ್ಕೊಂತ ಇರೋರು, ನಾವೆಲ್ಲ ಸೇರಿ ನಮ್ಮ ಅಧಿವೇಶನವನ್ನು ಆಂಗ್ಲ ಭಾಷೆಯಲ್ಲಿ ಮಾಡ್ತಾ ಇದೀವಿ ಅಂದ್ರೆ ಧಿಕ್ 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 ಅಂತ ಕಿರ್ಚ್ಕೊಂಡ್ರು. ನಾವೆಲ್ಲ ಸೇರಿ ನಾವೇ ಎಕ್ಸಾಂಪಲ್ ತೋರಿಸ್ಬೇಕು, ನಮ್ಮ ಕನ್ನಡ ಭಾಷೆಯಲ್ಲಾದ್ರೂ ಮಾಡ್ಬೇಕು, ಸಂಸ್ಕೃತ ಭಾಷೆಯಲ್ಲಾದ್ರೂ ಮಾಡ್ಬೇಕು. ಅದೆಂತ ಇದು ದುಸ್ಥಿತಿ, ಆಂಗ್ಲ ಭಾಷೆಯಲ್ಲಿ ಇಲ್ಲಿ ವ್ಯವಹಾರ ಮಾಡ್ತಾ ಇದೀವಿ, ನಾವೇ ಹೆಂಗ್ ಮಾಡಿದ್ರೆ ಮತ್ತೆ ಭಾರತ ದೇಶ ಹೆಂಗ್ ಮುಂದೆ ಹೋಗುತ್ತೆ ಅಂತ ಅವಾಗ ಜೋರಾಗಿ ಹೇಳಿದ್ರು, ಧಿಕ್ ಧಿಕ್ ಅಂತ. ಅವರು ಸಂಸ್ಕೃತದಲ್ಲಿ ಭಾಷಣ ಕೊಟ್ರು. ಅವಾಗ ತುಂಬಾ ಕೇಳಲೇಬೇಕದು, ಅವಶ್ಯಂ ಶ್ರೋತವ್ಯಂ ತತ್ರ ಸಹ ಕೋಪೇನ ವದತಿ ಧಿಕ್ ಧಿಕ್ ಭವತಃ ಸರ್ವಾನ್ ಧಿಕ್ ಧಿಕ್ ಇತಿ ಉಕ್ತ್ವಾ ಕಿಮರ್ಥಂ ಆಂಗ್ಲ ಭಾಷಾಯಾಃ ಪ್ರಯೋಗಃ ಇತಿ ಸಹ ಸರ್ವಾನ್ ತರ್ಜಯತಿ. ಅಸ್ತು, ಅತ್ರ ಅನ್ಯಃ ಪ್ರಶ್ನಃ ನಾಸ್ತಿ ಚೇತ್ ಅಗ್ರೆ ಗಚ್ಚಾಮಃ. लिंक अस्तु वा महोदय? लिंक अस्ति वा? आमाम्, अस्ति तद् अस्माकं गणे स्थापयामि. तस्य भाषणं सम्यक् मुद्रितम् अस्ति, तद् अस्माकं गणे स्थापयामि. अस्तु महोदय। अग्रे गच्छामः वा कथायाम्? अस्तु, इदानीम् अन्यः कः पठितुम् इच्छति? महोदय ಕೆಳಗಡೆ ಬರಬೇಕು. आम् आम्. सत्यप्रेमा भगिनी पठति वा भवती? ಪಠಿತುಂ ಇಚ್ಛಾಮಿ. ಮೇಲ್ಗಡೆ ಬರಬೇಕು, ಇನ್ನೊಂದು ಪ್ಯಾರಾಗ್ರಾಫ್ ಇದೆ. एतत् समाप्तं. तत्र प्रवृत्तिः त्याज्या इति उक्तवान् गुरुः. अधुना एषः भागः महात्मन् नः चौर्यं कदापि मया त्यजतं भवेत्, तदेव मम वृद्धिः। कुटुम्ब पोषणाय
च किमप्यत्यन्तमया किमपि भवती वदतु किमपि किमपि अन्यत् किमपि अन्यत् मया मया न ज्ञायते न जानाये ज्ञायते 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 द्यूतः कालक्षेपाय स्वीकृतो विनोदः एव तं विना दिवां मे कालः कथं गच्छति अत्र अतः द्यूतोऽपि त्यक्तुम् अशक्य एव इत्युक्तं चोरेण। सम्यक्। अस्य भागस्य परिशीलनं कुर्मः। अत्र अशक्यः एव। अन्ते वाक्यं न अवगतम्। तत्र एषः किं वदति प्रतिवदति। अत्र गुरुः किमपि वदति तदुत्तरत्वेन अधुना युवकः भाषणं करोति। अन्ते किं वदति इदानीं कालक्षेपाय दिवा अहं द्यूतं खेलामि। यदि अहं द्यूतं न खेलामि तर्हि दिवा कथं कालः गच्छति? अहम् अन्यत् किमपि कर्तुं न शक्नोमि। अतः द्यूतः अपि त्यक्तुम् अशक्यः एव। रात्रिकाले चौर्यं करोमि किमर्थं? कुटुम्बपोषणाय। दिवा द्यूतं क्रीडामि किमर्थं? अहं न तथा न करोमि चेत् कालः कथं गच्छति? I don't know how else to spend my time. अतः त्यक्तुम् अशक्यः एव। I cannot leave it. I have to do it. अन्ते द्वे पदं न अवगतम्। इत्युक्तं चोरेण। इति उक्तं सेड् केन? चोरेण। इति उक्तं चोरेण, इत्युक्तं चोरेण। अत्र संधिः भवति, यकारः आगच्छति, इत्युक्तं यकारः आयाति। अस्तु। अन्यन्मया he knows only chora. ಸರ್ ಹಾಗಿದ್ರೆ ಅದು ಕರ್ಮಣಿನ ಸರ್? ಅದು ಅವಶ್ಯಕಃ एव इत्युक्तं चोरेण इति कर्मणि प्रयोगः। कर्तरि कर्मणि बहुधा मिक्स् कुर्वन्ति जनाः, इत्युक्ते तत्र भवति एव। सर दिस वन सर किमप्यन्यै अत्र सन्धि अस्ति। Can you split and show me, sir? I will split. So the first word is kimapi. Okay. Second word is anyat. Okay. Third word is maya. Kimapi anyat maya. Kimapyanyan maya. This takara will become nakara. Kimapyanyan maya. किम प्लस अपि किमपि, किमपि प्लस अन्यत् किमप्यन्यत्, किमप्यन्यत् प्लस मया किमप्यन्यन्मया, किमप्यन्यन्मया। ನನಗೆ ಇನ್ನೇನ್ ಮಾಡ್ಬೇಕಂತ ತಿಳಿತಿಲ್ಲ ಅಂತನ ಆ ತರ ಈಗ ನಂದು ಇದೇ ವೃತ್ತಿ. ಎಷ್ಟೋ ಇದೇನದು ವಂಶಗಳಿಂದ ಬಂದಿರೋ ಇದೇ ವೃತ್ತಿ. ಇದ್ ಬಿಟ್ರೆ ನನ್ಗೇನ್ ಬರಲ್ಲ, ಅದಕ್ಕೋಸ್ಕರ ನಾನು ಇದೇ ಮಾಡೋದು. ನನ್ನ ಕುಟುಂಬ ಪೋಷಣಕ್ಕಾಗಿ ನನ್ಗಿನ್ನೇನ್ ಬರಲ್ಲ, ನನ್ಗೆ ಇನ್ಯಾರು ಏನು ಹೇಳ್ಕೊಟ್ಟಿಲ್ಲ, ನನ್ಗಿನ್ನೇನು ಬರಲ್ಲ, ಅದಕ್ಕೋಸ್ಕರ ನಾನು ಇದೇ ಮಾಡ್ಬೇಕು. ಅದು ರಾತ್ರಿ ಕೆಲಸ ಆಯ್ತು. ಇವಾಗ ಡೇ ಟೈಮ್ ಅಲ್ಲಿ ನನಗ್ ದ್ಯೂತ ಬಿಟ್ಟು ಇನ್ನೇನ್ ಮಾಡಕ್ಕೂ ಗೊತ್ತಿಲ್ಲ, ಅದಕ್ಕೋಸ್ಕರ ಎರಡನ್ನೂ ನನಗ್ ಬಿಡಕ್ಕಾಗಲ್ಲ.
ಗುರುಗಳು ಹೇಳ್ತಾರೆ ಎರಡನ್ನು ಬಿಡಬೇಕು ಅಂತ, ಇವನ್ ವಾದಿಸ್ತಾ ಇದ್ದಾನೆ ಎರಡನ್ನು ಬಿಡಕ್ ಆಗಲ್ಲ ಅಂತ. ದ್ವಯಮಪಿ ತ್ಯಕ್ತುಂ ನ ಶಕ್ನೋಮಿ ಇತಿ ಏಷಃ ವಾದಂ ಕರೋತಿ, ಕಾರಣಮಪಿ ವದತಿ ಕಿಮರ್ಥಂ ಇತಿ. So this means it is anything else. I don't know anything else. La? I don't know इति अत्र कर्मणि प्रयोगः, अतः nothing else is known to me. Okay. If it is कर्तरि किमपि अन्यत् किमपि अहं न जानामि. But instead of अहं न जानामि, मया न ज्ञायते, कर्मणि प्रयोगः. See, whenever we face elders, usually in Sanskritam we see this in certain situations, people hesitate to use the word aham. How to escape then if you have to talk about yourself? Do karmani. Then instead of aham, you will say maya. So you don't have to get stuck in the situation where you have to use I. So you will talk in passive voice, so you never have to use the word I. I iti aham iti ahankarah. Ahankaram सूचयति इति. यदा ज्येष्ठाः सन्ति तदा जनाः कर्मणि प्रयोगेन एव व्यवहारं कुर्वन्ति, भाषणं कुर्वन्ति. अहं न जानामि, मया न ज्ञायते. न्यायते आत्मने न कर्मणि प्रयोग न यादु न्याय न जान न्यायते कर्मणि प्रयोगः. परस्मैपदी ಅಲ್ಲಿ जानामि अथवा जानाति. अत्र ಮೂಲಧಾತು ಯಾವುದು? ಜ್ಞಾಧಾತು. ಜ್ಞಾ ಮೂಲಧಾತು, ಅದಕ್ಕೆ ಯಕಾರ ಜೋಡಿಸಬೇಕು, ಅದಕ್ಕೆ ಆತ್ಮನೇಪದಿ ರೂಪಂ. ಜ್ಞಾಯತೆ, ಪಠ್ಯತೆ, ಯಕಾರ ಜೋಡಿಸಬೇಕು. ಆತ್ಮನೇನ ಕರ್ಮಣಿ ಪ್ರಯೋಗನ? ಕರ್ಮಣಿ ಪ್ರಯೋಗದಲ್ಲಿ ಪ್ರತಿಯೊಂದು ಧಾತುನು ಆತ್ಮನೇಪದಿ ರೂಪದಲ್ಲೇ ಇರುತ್ತೆ. ಅಸ್ತು ಮಗೋದಿ, ಅಸ್ತು ಅಸ್ತು. ಮೂಲಧಾತು ಅತ್ರ ಮೂಲಧಾತುಃ ಉಭಯಪದಿ ಧಾತುಃ अस्ति. जानाति जानते इति जानीते, जानाति जानीते इति उभयपदी धातुः. एकवारम् अत्र दर्शयामि, भवतां नो चेत् तत्र क्लेशः भवेत्. उभयपदी धातुः ज्ञाधातुः. परस्मैपदी रूपाणि जानाति जानीतः जानन्ति, आत्मनेपदी रूपाणि जानीते जानाते जानते. इदानीं कर्मणि रूपं पश्यामः. एतानि रूपाणि कर्तरि सन्ति, कर्मणि कथं भवति इति पश्यामः. कर्मणि आत्मनेपदी रूपम् एकमेव भवति. ज्ञायते ज्ञायेते ज्ञायन्ते. भावकर्मणो अत्र सप्तमी विभक्तिः द्विवचनं. भावे च कर्मणि च. अहम् एतावत् पर्यन्तं भावे प्रयोगः इति विषयम् अहं न बोधितवान्. कर्तरि प्रयोगः, कर्मणि प्रयोगः, तृतीयः प्रयोगः अस्ति भावे प्रयोगः इति. तस्मिन् विषये अहम् एतावत् पर्यन्तं न उक्तवान्, किन्तु भावे कर्मणि च, भावकर्मणोः इति सप्तमी विभक्तिः द्विवचनम्. In both these usages, in bhava usage and karmani usage iti artha. Three types are there: kartari, karmani, bhave. Astu. Agre gachamah va? Idanim etavan bhagah. Yoganand Mahodaya, bhavan patati va? आं महोदय. तथैव आवां चोरितस्य धनस्य समभागस्वामिनौ भागस्वामी. ओ क्षम्यताम् अत्र अस्ति क्षम्यताम्. I went off to page 3, page 2. Please read again. क्षम्यताम्. चोरः यथार्थं भणति महापुरुषो ज्ञात्वा संतुष्टो भूत्. करेक्ट. संतृप्तो भूत्.
परं तेन किञ्चिदपि नोक्तं महोदय नोक्तं नोक्तम् पुनरपि चोरः तस्य पादयोः शिरः निधाय स्वामिन् अनुग्रहं कुरु मां शिष्यं कृत्वा तव बोधामृतेन समुद्र आश्रुः अवादित् सम्यक् पठितम् अहमेकवारं पठामि चोरः यथार्थं भणति इति अत्र केवलं पदच्छेदं करोमि भणति प्लस् इति अत्र भणति प्लस् इति भणति इति अत्र मीनिंग भणति भणति नाम वदति वदति कथयति गदति भणति समानाः अर्थाः अत्र किं संतृप्तः प्लस अभूत् अत्र अवग्रह चिह्नम् अस्ति अतः भूत् इत्येव दृश्यते अग्रे संतृप्तः अभवत् इति अर्थः अत्र why do we put avagraha as yet till now we knew only through in stotras and all in prose order how it works sir किमपि नास्ति इदानीं I will give two options संतृप्तो भवत् this is to write without avagraha now this is to write संतृप्तो भवत् okay two options in this no avagraha in this avagraha is there both are correct only both are correct usages avagraha gives us a clue that before the sandhi happened there was an akaraha here it is just a reminder to us it is something that sandhi bidisidaga अभवत् ಅಂತ ಬರುತ್ತೆ ಅಂತ अभवत् ಅಂತ ಜ್ಞಾಪಯಿತುಂ तत्र अकारः अस्ति मा विस्मरन्तु इति अस्मान् ज्ञापयितुम् अवग्रहः इति कश्चन तत्र चिह्नविशेषः स्थापितः ಛಂದಸ್ಸು ಸರಿಪಡಿಸೋದಕ್ಕೋಸ್ಕರ ಸ್ತೋತ್ರದಲ್ಲಿ ಇರುತ್ತೆ ಅಂತ ಕೇಳಿದ್ವಿ ಸರ್ तत्र छन्दसः कारणार्थं नास्ति सन्धिकार्ये एवम् आगच्छति ओके ओके सामान्य को ಅಂತ ಬಂದಾಗೆಲ್ಲ ಯಾವಗ್ರಹ ಬರುತ್ತಲ್ಲ ಮಹೋದಯ को यत्र इदानीं विसर्गः प्लस् अकारः यत्र यत्र एवं व्यवस्था अस्ति तदा विसर्गस्य ओकारः भवति अकारस्य अवग्रहः भवति संतृप्तो अभूत् मूले किमस्ति विसर्गः अकारः अकारस्य स्थाने एस् विसर्गस्य स्थाने संतृप्तो इति अभवत् ओकारः यत्र यत्र एतादृशं सन्धिकार्यम् अस्ति तत्र सर्वत्र अकारं ज्ञापयितुमेव एषा व्यवस्था वर्तते swara or any mridu vyanjana comes it will become will become lopana sir अस्माकं परिचय पाठ्यक्रमे विसर्गसन्धिः अस्ति अग्रे वयं पठामः yes sir तस्य ज्ञानमपि भवतां सर्वेषां सम्यक् भविष्यति भगवद्गीतेಯಲ್ಲಿ ಈ ತರ ಜಾಸ್ತಿ ಬರುತ್ತಲ್ಲ ಮಹೋದಯ सर्वत्र यत्र यत्र सन्धिकार्यं क्रियते तत्र भवति एव अवग्रह चिह्नम् ಭಗವದ್ಗೀತೆ ಪಠಣ ಮಾಡ್ತಾರೆ ತುಂಬಾ ಸತಿ ಕೇಳಿಸ್ಕೊಂಡಿದ್ದೀನಿ ಈ ತರ ವಿಸರ್ಗ ಬರೋ ಜೊತೆಗೆ ಓಕಾರನೇ ಹೇಳ್ತಾರೆ
इदानीं कथा अवगम्यते वा? भवन्तः कथाम् अवगच्छन्ति वा? बोधामृतेन न अवगतम्। सः किं वदति? बोधः, बोधः नाम ज्ञानं, बोधः नाम ज्ञानं, तद् ज्ञानमेव अमृतं, सामान्यं ज्ञानं नास्ति, अमृतं, तत् अमृतवत् तद् ज्ञानं, तेन अमृतेन, अमृतज्ञानेन माम् उद्धर, uplift me with that nectar like wisdom. बोधः नाम ज्ञानं, बोधः एव अमृतं. See, अमृतं if you take, what will happen? निर्जीवः अपि सजीवः भवति. मरणं प्राप्तः जनः यदि अमृतं पिबति तर्हि सः पुनः जीवति. इदानीं युवकः चोरः अस्ति इत्युक्ते सः किम् उत्तममार्गे न प्रचलति, अतः अमृतस्य पानं कृत्वा सः उत्तममार्गे अग्रे गन्तुम् इच्छति, पुनः नूतनं जीवनं सः इच्छति. कथं तर्हि? अमृतस्य पानेन, by drinking this अमृतं. which अमृतं? बोधः, बोधः ज्ञानमेव अमृतम् इति. अपि च सः आश्रुः वा? सः अश्रु अवादीत्. वेरी गुड क्वेश्चन. साश्रुः, अश्रु, अश्रु, अश्रु means tear. Sashru means here refers to with. Sashru means kannalli neer itkondu. Ashru sahitah, with tears in his eyes. He told this. Means a genuine prayer anta. With moist eyes he spoke these words, which means he was very serious and sincere in his prayer. Astu. Ashru, ashru. अश्रु इज नपुंसकलिंगम पदम. अश्रु, अश्रुणि, अश्रूणि. एकवारं दर्शयामि. उत्तमः प्रश्नः. अश्रु उकारान्तः नपुंसकलिंगः शब्दः. अश्रु, अश्रुणि, अश्रूणि. So now साश्रुः will mean अश्रुभिः, the tritiya vibhakti bahuvachanam, with tears. Ashrubhihi sahitah, with tears he told these words. Iti artah. Ashru, ashru ityukte tatra angla bhashayam tear drop ityeva artah asti. Ashru. तृतीय भरत महोदय. साश्रु, स प्लस एकवारं लिखामि. स प्लस अश्रु will become sashru. The meaning of sa here is we have to expand it as sahita. Sahita andre with, ashru jotte. So with ashru ant helbekadre tritiya vibhakti helbeku. अत्र प्लूरल ಹೇಳ್ತಾ ಇದ್ದೀನಿ, ಬಹುವಚನ, ಯಾಕಂದ್ರೆ ಟಿಯರ್ಸ್ ಅಂತ. ಅಶ್ರುಭಿಃ ಸಹಿತಃ ಅವಾದೀತ್ ಇತಿ. क्षम्यतां महोदय, एतत् अवादीत् इति क्रियापदम् अस्ति खलु? एतत् अवदत् इति एव अर्थः खलु? अर्थः तु अवदत् इत्येव, किन्तु अत्र अवादीत्, अभूत्. पुनः उत्तमः प्रश्नः. पश्यामः अत्र किं रूपम् अस्ति अवादीत् इति. तथा भिन्नं क्रियापदं वा, लकारः भिन्नः वा इति पश्यामः. अत्र दृश्यते वा अवादीत्. अत्र कः लकारः? लुङ् लकारः. वयं तु किम् अवदत् इति जानीमः. अवदत् कुत्र अस्ति? वदति, वदिता, वदिष्यति, वदतु. अवदत् अत्र अस्ति किल? अवदत्. आं महोदय. लङ् लकारः, किन्तु अत्र अवादीत् इति लुङ् लकारः. लुङ् लकारः अपि पास्ट टेन्स् एव अस्ति, किन्तु कश्चन सूक्ष्म भेदः अस्ति. अनन्तरं कदाचित् वदामि.
किन्तु अर्थः समानः। धन्यवादः महोदय। अभूत्, अभूत् अपि लुङ् लकारः, अभूत्, अभवत् इति लङ् लकारः, अभूत् इति लुङ् लकारः, अत्र पुनः दृश्यते लुङ् लकारः अभूत्। भूतकालसूचकम् एव पदम्, it is a past tense, a different way of telling past tense. Abhavat we are all familiar, abhoot is another word. Why this variation? Sometime later when I will inform. So in this both abhoot and avadit. Agre gacchāmah. Idanim Pratibha Bhagini. Etam bhagam patatu. This much. अस्तु महोदय। महापुरुषः उवाच बाढं तव दुर्गुणेषु कमप्येकं त्यज त्वां शिष्यम् अङ्गीकरिष्यामि। महाभाग क्षणमेतत् आरभ्य असत्यं न वदिष्यामि इति चोरः प्रतिज्ञां कृतवान्। शुभं भवतु, एकामेव इमां प्रतिज्ञां सदीक्षः पालय इत्याशीः दत्त्वा तं गुरुः अनुगृहीतवान्। सम्यक्, उत्तमं भगिनि। सर्वे पुनः भवन्तः सर्वे स्वेषु स्वेषु मनस्सु पठन्तु। अग्रे वदामि वा महोदय? किञ्चित् अत्र स्थगनं भवतु। यदि प्रश्नः अस्ति चेत्, तस्य संशयः अस्ति चेत् तस्य निवारणं कृत्वा अग्रे गच्छामः। अस्तु महोदय। सर्वैः अवगन्तव्यमिति मम। बाढम् इति किम्? अहम् उक्तवान् किल, उत्तमं साधु, तद्वदेव बाढम्। कमप्येकं त्यज। इदानीं तव दुर्गुणेषु इत्युक्ते तस्य युवकस्य बहवः दुर्गुणाः सन्ति। तेषु दुर्गुणेषु कमपि एकं दुर्गुणं त्यज। Let go of at least one bad quality. तदा त्वां शिष्यम् अङ्गीकरिष्यामि. Then I will accept you as my disciple. एकं कमपि एकं दुर्गुणं त्यज। सदीक्षः किमस्ति? इदानीं सदीक्षः, दीक्षा इत्यस्य कः अर्थः? कन्नड भाषा किल? कोडुगे अಲ್ಲ, कोडुगे। English? Offering. Not offering. ದೀಕ್ಷಾ ಬದ್ಧನಾಗಿರುವುದು. ದೀಕ್ಷಾ, something like a vow. ಪ್ರತಿಜ್ಞೆ. Pratigna is promise. It's Committed to so that. Committed to the vow. Yes, committed to the promise. That is the meaning, but let's see if a little more. Kannada dictionary I prefer. So ದೀಕ್ಷಾ ನಿಯಮವನ್ನು ಹಿಡಿಯುವುದು, ವ್ರತಧಾರಣೆ ಮಾಡುವುದು, ಟು ಕಮಿಟ್. ದೀಕ್ಷಾ ಇಸ್ ಟು ಕಮಿಟ್. ಸದೀಕ್ಷಃ ಮೀನ್ಸ್ with a sense of commitment. So he just didn't make a promise, he made a promise with an intent to fulfill it iti arthah. So sadikshah means ವ್ರತ ಮಾಡೋದು ತರ ಅಲ್ಲ ಮಹೋದಯ? ಆ ಭಾವ ಭಾವ. ದೀಕ್ಷಯಾ ಸಹಿತಃ
That is how we have to elaborate that words. Dikshaya sahitaha means with a sense of commitment to deliver. He took that promise. Dikshaya sahitaha sadikshaha. ನರಸಿಂಹ ವ್ರತಕ್ಕೆ ದೀಕ್ಷೆ ತಗೊಂಡಿರ್ತಾರೆ. ನರಸಿಂಹ ವ್ರತಕ್ಕೆ 16 ದಿನ ದೀಕ್ಷೆ ತಗೊಂಡು ಉಪವಾಸ ಮಾಡ್ತಾರೆ. ಒಂದ್ಸತಿ ಮಾಡಿದ್ದೀನಿ ನಾನು ಅಷ್ಟೇ. ಮೇಘನಾ ಅವಗತಂ ವಾ? इत्याशिः इति आशः वा किम् अस्ति? इति प्लस आशीः. आशीः नाम आशीर्वाद. आशीः. वेरी गुड क्वेश्चन. आशीः पश्यामः. आशीः then आशीः is a द्वितीया विभक्ति padam, like pustakam dattva, grantham dattva. So आशीः इत्याशीः दत्वा. एकवचनं सारी अत्र आशीः दत्वा. इत्याशीः. आशिष् शब्द मीन्स आशीर्वचनम् अत्र अस्ति. आशीर्वचनं दत्वा. अस्तु. But see the meaning. There's another meaning for this. Visha purna ahi damshtra. It also refers to the fangs of a snake that is filled with poison. The same word is blessings as well as the fangs of a snake that is filled with poison. Strange blessing, benediction. But this other meaning is also there. Visha purna ahi damshtra. ಸುದೀಕ್ಷಾಗೆ ಏನ್ ಹೇಳಿದ್ರಿ ಸರ್? ದೀಕ್ಷಯ ಸದೀಕ್ಷಃ. ಸದೀಕ್ಷಃ ಸಾರಿ ಸದೀಕ್ಷಃ. ದೀಕ್ಷಯಾ ಸಹಿತಃ. दीक्षया सहितः. ओके. अत्र समासः अस्ति. समासः नाम तत् समासः विग्रहवाक्यम् इति. अत्र एतत् विग्रहवाक्यम् इति उच्यते. एतत् समस्तं पदम् इति उच्यते. एक्सपेंशन इज कॉल्ड विग्रहवाक्यम. कंडेन्स्ड फॉर्म इज कॉल्ड समस्तपदम्. So दीक्षया सहितः is condensed into सदीक्षः. अग्रे मेघना भगिनी. गच्छति काले स तस्करः राजभवने चौर्यं राजभवने चौर्यं कर्तुमुद्युक्तः हर्म्यस्य उपरितलं प्राप. तत्र राजा अपि विनिद्रः. वायुसेवनाय इतस्ततः सञ्चरति स्म. स तस्करस्य पदध्वनिं श्रुत्वा कस्तत्रेति पृष्टवान्. तस्करः तस्य समीपं गत्वा अहं चोरः इत्यकथयत्. इति अकथयत्. अत्रापि विसर्गः सः सः. सर्वे पश्यन्तु पुनरेकवारं. महोदय, अत्र गच्छति इति क्रियापदम् अस्ति. अत्र अर्थः भिन्नः भवति खलु?
गच्छति काले अत्र क्रियापदं नास्ति अत्र नामपदमस्ति सप्तमी विभक्तिः नामपदमस्ति सप्तमी विभक्तिः एकवचनं तत्र कथम् इति अहं निरूपयामि बालः गच्छन् भाषणं करोति इत्यस्य कः अर्थः बालः गच्छन् भाषणं करोति ಹೋಗಿ ಹೋಗುತ್ತಾ ಹೋಗುತ್ತಾ ವೈಲ್ ಗೋಯಿಂಗ್ ಏನ್ ಮಾಡ್ತಾನೆ ಭಾಷಣವನ್ನ ಮಾಡ್ತಾನೆ करेक्ट सो गच्छन् इति एतत् पदम् इस् गम धातु प्लस शत्रु प्रत्ययः the artha will the meaning it gives is present continuous in iti ಆಂಗ್ಲದಲ್ಲಿ ಹೇಳ್ತೀವಿ present continuous गच्छन् शब्दस्य एव सप्तमी विभक्तिः एकवचनं रूपं भवति गच्छति as time passes इति अर्थः तत्र कथं गच्छति काले इति सति सप्तमी ಅನ್ನೋದನ್ನ ನೀವು ಮುಂಚೆ ಕೇಳಿದಿರಾ आम् महोदय सति सप्तमी ಅಂತ आम् महोदय न महोदय ये पूर्वं जानन्ति तेषां कृते वदामि अत्र सति सप्तमी अस्ति बाले गच्छति पिता आगच्छति इदानीं यदि अत्र किञ्चित् वाक्यपरिवर्तनं करोमि बाले गच्छति पिता आगच्छति मग होग्ता इरಬೇಕಾದ್ರೆ ತಂದೆ ಬಂದ್ರು इति अर्थः भवति बाले गच्छति पिता आगच्छति तत्र बाले गच्छति इत्यत्र नामपदम् अस्ति सप्तमी विभक्तिः एकवचनं पिता आगच्छति इत्यत्र क्रियापदम् अस्ति गच्छति काले इति समानं सति सप्तमी इति भवन्तः एतत् शृण्वन्तु सति सप्तमी इति किं सति सप्तमी किम् अस्ति इति कदाचित् अग्रे अहं बोधयामि as time passed इति अर्थः see that means this taskara this प्रथमं वाक्यं कन्नड भाषायां वदतु तर्हि भवती मम कन्नड भाषायाः परीक्षणं करोति महोदय अहं बेंगलूरु कन्नड भाषाम् उपयुज्य मम कन्नड भाषाम् उपयुज्य वदामि मम परीक्षणं मा कुर्वन्तु ಹೋಗ್ತಾ ಹೋಗ್ತಾ ಈ ಒಂದು ಕಳ್ಳ ಪ್ರೋಗ್ರೆಸ್ ಆಗ್ದ ಬಹುಶಃ ಮಾಮೂಲವಾಗಿ ಅವನು ಬಜಾರಲ್ಲಿ ಕಳ್ತನ ಮಾಡ್ತಾ ಇದ್ದ ಬಟ್ ಈಗ ಅವನಿಗೆ ಧೈರ್ಯ ಬಂದಿದೆ ಸ್ಕಿಲ್ ಎಲ್ಲ ಡೆವಲಪ್ ಆಗಿದೆ ಈಗ ಡೈರೆಕ್ಟ್ ರಾಜಭವನ್ ಅನ್ನೇ ಅಟ್ಯಾಕ್ ಮಾಡಿದ್ದಾನೆ ಸೊ ಹೋಗ್ತಾ ಹೋಗ್ತಾ ಅವನು ಬೆಳೆದಿದ್ದಾನೆ ಕಾನ್ಫಿಡೆನ್ಸ್ ಅಲ್ಲಿ ಸಮಯ ಕಳೆದಂತೆ ಅಂತ ಇಷ್ಟೊಂದು ಕೆಲವೊಂದು ದಿವಸ ಆಯ್ತು ಇವಾಗ ಗುರುಗಳಲ್ಲೆಲ್ಲ ಭೇಟಿಯಾಗಿ ಇದೆಲ್ಲ ಚರ್ಚೆ ಎಲ್ಲ ಆಯ್ತು ಅಂತ ಇಲ್ಲಿವರೆಗೂ ನಮ್ಗೆ ಗೊತ್ತಾಯ್ತು ಅದಾದ್ಮೇಲೆ ಸುಮಾರು ದಿವಸ ನಡೀತು ಅದಾದ ನಂತರ ಈ ಒಂದು ಸಂದರ್ಭ ನಡೀತಾ ಇದೆ ಅಂತ ನಮ್ಗೆ ಹೇಳಲಿಕ್ಕೆ ಗಚ್ಚತಿ ಕಾಲೆ ಅಂತ ಪದ ಪ್ರಯೋಗ ಅಥವಾ ಸಮಯ ಕಳೆದಂತೆ ಅಂತ ಹೇಳ್ಬೋದು ಹೇಳ್ಬೋದು ತಥಾ ವಕ್ತುಂ ಶಕ್ಯತೆ उपरितलम् इत्यस्य कः अर्थः सज्जे इति कन्नड भाषायां वदन्ति किम् इति सज्जा इति कन्नड भाषायां वदन्ति अत्र सज्जा इति नास्ति अत्र उपरि नाम किं मेले ಅಂತ उपरितलम् इत्युक्ते लैक् टाप मोस्ट फ्लोर इति अर्थः ಭೂತಲಂ ಅಂತ ಹೇಳ್ತೀವಲ್ವಾ ತದೇವ ಉಪರಿತಲಂ ಅಂದ್ರೆ ಮೇಲಿನ ಭಾಗ ಅಂತ ವಾಯು ಸೇವನಾಯ ವಾಕ್ ಟೆರೆಸ್ ಮೇಲೆ ಟೆರೆಸ್ಸೋ ಬಾಲ್ಕನಿನೋ ರಾಜನ್ಗೆ ನಿದ್ದೆ ಬರ್ತಾ ಇರ್ಲಿಲ್ಲ ವಿನಿದ್ರಹ ನಿದ್ದೆ ಬರ್ತಾ ಇರ್ಲಿಲ್ಲ
ವಾಯುಸೇವನಂ. ವಾಯುಸೇವನಂ ಅಂದ್ರೆ ಆಯ್ತಪ್ಪ ಸ್ವಲ್ಪ ಲೆಟ್ ಮಿ ಗೆಟ್ ಸಮ್ ಫ್ರೆಶ್ ಏರ್ ಅಂತ ಹೇಳ್ತಾರಲ್ವಾ, ತುಂಬಾ ಸ್ಟ್ರೆಸ್ ಆಗಿದೆ, ಲೆಟ್ ಮಿ ಗೆಟ್ ಸಮ್ ಫ್ರೆಶ್ ಏರ್, ಲೆಟ್ ಮಿ ಗೋ ಫಾರ್ ಅ ವಾಕ್. ವಾಯುಸೇವನಂ ಅಂದ್ರೆ ಟು ಗೆಟ್ ಫ್ರೆಶ್ ಏರ್. ಇತಸ್ತತಃ ಇಲ್ಲಿ ಅಲ್ಲಿ ಓಡಾಡ್ತಾ ಇದ್ದ. क्षम्यतां महोदय, हर्म्यस्य इति पदस्य अर्थं किं? उत्तमः प्रश्नः. भवनं नाम बिल्डिंग, हर्म्यं हर्म्यं नाम ಬಂಗ್ಲೋ. ಇವಾಗ ಮನೆಗಳಿರುತ್ತೆ, ದೊಡ್ಡ ಮನೆ ಹೇಳ್ತೀವಿ. ಇನ್ನ ಚೆನ್ನಾಗಿರೋ ದೊಡ್ಡ ದೊಡ್ಡ ಮನೆ ಇದ್ರೆ ಅದಕ್ಕೆ ಏನ್ ಹೇಳ್ತೀವಿ ನಾವು? ಅರಮನೆ ಅಂತ ಹೇಳ್ತೀವಲ್ವಾ, ಬಂಗ್ಲೋ ಅಂತ. ಓ ಹರ್ಮ್ಯಂ, ಹರ್ಮ್ಯಂ ನಾಮ ತದ್ ಬೃಹತ್ ಭವನಂ, ಮಹಾರ್ಗಂ ಬೃಹತ್ ಭವನಂ, ವೆರಿ ಎಕ್ಸ್ಪೆನ್ಸಿವ್ ಹೌಸ್ ಇತಿ ಅರ್ಥಃ. ಹರ್ಮ್ಯಂ ಮ್ಯಾನ್ಷನ್. ಮ್ಯಾನ್ಷನ್. ಮಹೋದಯ, ಇದು ಕರ್ತುಮುದ್ಯುಕ್ತಃ. ಉದ್ಯುಕ್ತಃ ಅಂದ್ರೆ ರೆಡಿ. ಕಿಂ ಕರ್ತುಂ ಉದ್ಯುಕ್ತಃ? ಚೌರ್ಯಂ ಕರ್ತುಂ ಉದ್ಯುಕ್ತಃ. ಹಿ ವಾಸ್ ರೆಡಿ ಟು ಡೂ ದಿಸ್ ಚೌರ್ಯ ಅಂದ್ರೆ ಬೆಲ್ಟು, ರೋಪು ಎಲ್ಲ ಸಿದ್ಧವಾಗಿದ್ದಾನೆ ಅಂತ. ಅದೆಲ್ಲ ಸಿದ್ಧ ಮಾಡ್ಕೊಂಡು ಉದ್ಯುಕ್ತಃ. ಉದ್ಯೋಗ ಅಂತ ಪದ ಕೇಳಿದಿರಲ್ವಾ? ಉದ್ಯೋಗ ಅಂದ್ರೆ ಕೆಲಸ. ಉದ್ಯುಕ್ತಃ ಅಂದ್ರೆ ಕೆಲಸ ಮಾಡ್ಲಿಕ್ಕೆ ರೆಡಿ ಇದಾನಂತ ಅರ್ಥ. ಓಕೆ. अस्तु, अग्रे गच्छामः. अस्माकं गणे अद्य अन्ये के सन्ति? हू हेस् नाट् रेड् टिल् नौ? राधिका पुत्तूर् भगिनी, राधिका भगिनी. ಕೇಳಿಸ್ತಿಲ್ಲ ರಾಧಿಕಾ ಭಗಿನಿ. परन्तु राजा स्वाकारं निगूह्य तस्य भुजस्कन्धे करं निधाय अहम् अपि चोर एव अस्मिन् भवने सर्वमहं जानामि। आगत आवां द्वौ मिलित्वा एव चौर्यं महोदय कुर्वः इति अवदत्। इदानीं राजा आश्चर्यचकितः अभूत्. किमर्थं राजा आश्चर्यचकितः अभूत्? तत्र राजा पृच्छति कः तत्र इति. एषः अहं चोरः इति उद्घोषणं करोति. नाने कಳ್ಳ ಅಂತ ಅವನು ಹೇಳ್ಕೊಂತಾನೆ. अतः राजा आश्चर्यवान् भवति. कोऽपि चोरः अहं चोरः इति न वदति, किन्तु अत्र एषः अहं चोरः इति वदति. किमर्थं वदति तथा अहमेव चोरः इति? यतोहि सः प्रतिज्ञां कृतवान्. अहं सत्यमेव वदामि इति गुरोः समीपं प्रतिज्ञां कृतवान्. तस्य आचरणं करोति. तर्हि राजा किं करोति? स्व आकारं निगूह्य. राजा न वदति अहं राजा इति. सः स्वस्य आकारं निगूह्य गोपयित्वा तस्य चोरस्य भुजस्कन्धे ऑन टॉप ऑफ हिस् शोल्डर हस्तं संस्थाप्य करं निधाय अहमपि चोरः एव इति राजा वदति. अस्मिन् भवने सर्वमहं जानामि, आगच्छ मिलित्वा चोरकार्यं कुर्वः इति राजा वदति. राजा तु जानाति कुत्र कुत्र किं किं स्थापितम् अस्ति राजभवने इति. अत्र कः प्रत्ययः? निधाय. ल्यप् प्रत्यय. नी उपसर्ग, धा धातु, ल्यप् प्रत्यय. अर्थः अस्ति स्थापयित्वा.
स्थापयित्वा इति अर्थः। अस्तु, अग्रे गच्छामः। राधिका भगिनी, इतोपि किञ्चित् भवती एव पठतु। एतावत्पर्यन्तम्। आवां चोरितस्य धनस्य समभागस्वामिनौ महोदय समभागस्वामिनौ भवावः। तथास्तु। अहमन्तर्गत्वा कोष्टकस्य कुच्चिकाम् आनयामि। त्वम् अत्रैव तिष्ठ इति राजा कुञ्चिकाम् अनाप्य चोरस्य निधाय कुञ्चिकाम् आनाय चोरस्य हस्ते निधाय गच्छ। तस्मिन् द्वितीयकोष्ठे राजधनानि विद्यन्ते। अहमत्र रक्षणोद्योगीव तव शुभागमनं प्रतीक्षे इत्याह। उत्तमम्। इति उवाह। ಅದು ಬಿಡಿಸಿ ಹೇಗೆ ಮೇಡಮ್ ಮಹೋದಯ? इति आह। तर्हि राजा किं वदति? तथैव। चोरः किं वदति? तथैव भवतु, मिलित्वा चोरकार्यं साधयावः। आवां चोरितस्य धनस्य समभागस्वामिनौ भवावः। स्वामी इत्युक्ते अधिकारी। तर्हि चोरितं धनम् उभयोः भवतु। अर्धं चोरस्य, अपरार्धभागं तत्र महाराजस्य, किन्तु सः अपि अहं चोरः इत्येव वदति। तथास्तु। अहम् अन्तर्गत्वा कोष्ठः नाम रूम्, प्रकोष्ठः। कुञ्चिका इत्यस्य कः अर्थः? कुञ्चिकाम् आनयामि, त्वम् अत्रैव तिष्ठ इति राजा कुञ्चिकाम् आनयति, चोरस्य हस्ते स्थापयति। स्थापयित्वा वदति, चोर गच्छ। तत्र द्वितीयकोष्ठः अस्ति। तस्मिन् द्वितीयकोष्ठे राजधनानि सन्ति, किन्तु अहम् अत्र बहिः स्थित्वा रक्षण उद्योगी, सेक्यूरिटी गार्ड, रक्षण उद्योगी इव तव शुभागमनं प्रतीक्षे इति राजा वदति। इदानीम् अन्यः कश्चन रक्षकः आगच्छति चेत् तर्हि द्वौ अपि गृहीतौ भवतः। अतः एकः बहिः तिष्ठति। इदानीम् अस्माकं शालायामपि यदा छात्राः कोलाहलं कुर्वन्ति तर्हि छात्राः किं कुर्वन्ति? एकं मित्रं ते वदन्ति, भवान् तत्र द्वारस्य समीपे तिष्ठतु, यदि अस्माकम् अध्यापकः आगच्छति चेत् झटिति सूचयतु। तावत्पर्यन्तं छात्राः सर्वे प्रकोष्ठे कोलाहलं कुर्वन्ति। तथैव एषः राजा तत्र बहिः स्थित्वा रक्षणं करोति, चोरः अन्तः गत्वा राजधनानि स्वीकरोति। आत्मनेपदी। किम् आत्मनेपदी? प्रतीक्षे इति आत्मनेपदी। विद्यन्ते धन विद्यते, विद्येते, विद्यन्ते। आम्, सत्यम्, आत्मनेपदी धातुः। इरुत्ते अर्थ अस्ति, सन्ति, भवन्ति, सः एव अर्थः। धनानि सन्ति, वर्तन्ते, विद्यन्ते, सन्ति, भवन्ति, समानः अर्थः अल्लिदे ಅಂತ। अस्तु, अग्रे गच्छामः। नागरत्न भगिनी, पठितुं शक्यते वा मास्तु वा?
ओ भग्नः जातः वा? नास्ति नास्ति। मित्राणि श्रूयते वा? आं महोदय। श्रूयते वा? सर्वे श्रोतुं शक्नुवन्ति किल? ನೀವು ಕೇಳ್ತಾ ಇಲ್ಲ ಮहोदय. No, no, no. Can't see. Avanti Bhagini, can you read? Okay. Would you like to read? Would you like to Yeah, read? yes, sir. Yeah, I will please. read. I will read. Yeah, Yes. Sorry, I didn't notice you or I missed you. Yeah. No problem. चोरः तं कोष्ठं प्राविशत्। तत्रैव सर्वाः पेटिकाः उद्घाटितवान्। तत्रैका पेटिका उद्घाटितवान्। किञ्चित् मन्दम् उद्घाटितवान्। तत्रैका पेटिका चोरस्य मनः समाकर्षत्। तस्यां वज्राणि बहुमूल्यासन्। तानि चोरः गृहीतवान्। झटित्येव तस्य हृदये तयोरुभयोः विभजन निर्णयः स्फुरितः। अतः सः विभजने क्लेशः मास्तित्यालोच्य वज्रामेकं पेटिकायामेव त्यक्त्वा द्वे वज्रे मुष्टौ निधाय बहिरागच्छत्. Okay, he took only 2 and he took 2 pieces. Okay. Why he took only 2? That's why he did divided, no? Samabhagam. So he thought if I take 3, then it's difficult to divide. So let me keep back 1 and take back only 2. Good. प्रश्नः अस्ति चेत् कस्यचित्? तयोरुभयोः. What does that mean? तयोः उभयोः. तद् शब्दः आदौ वदामि किं रूपम् इति. तद् शब्दः षष्ठी विभक्तिः द्विवचनं। तस्य तयोः तेषां तयोः प्लस उभयोः will become तयोरुभयोः. Of those two or amongst those two. Shashti vibhakti or Saptami vibhakti also. So amongst those two, vibhajana nirnayah, the decision to divide, spuritah, it flashed. Where? In his mind, hridaya. Okay. Therefore he keeps back 1. Atah saha vibhajane kleshah mastu iti मास्त्विति आलोच्य आलोचनं कृत्वा मास्तु इति आलोच्य. अत्र आकारः अस्ति. वज्रमेकं पेटिकायाम् एव त्यक्त्वा. He leaves 1 back in the box. द्वे वज्रे मुष्टौ. मुष्टि इत्युक्ते दिस् पाम्. मुष्टिः. मुष्टौ निधाय बहिः आगच्छत्. अस्तु महोदय. अन्येषां प्रश्नः? कोऽपि प्रश्नः? The same question, sir. Mastitva. मास्तु इति मास्तु इति आलोच्य मास्त्वित्यालोच्य मास्तु इति आलोच्य ಬೇಡ ಅಂತ ಆಲೋಚನೆ ಮಾಡಿ. ಅದನ್ನು ಲೆಪ್ ಆಗುತ್ತೆ ಸರ್. ಆಲೋಚ್ಯ ಲೆಪ್. आलोचनं कृत्वा इति अर्थः. अस्तु अग्रे
एकवारं पश्यामि अन्ये के सन्ति इति. अपर्णा भगिनी, नागरत्ना, अवन्ती, प्रतिभा, राधिका, मेघना, सत्यप्रेमा. अपर्णा भगिनी पुनः शक्यते वा पठितुं? हा हा. भोः इमे वज्रे एकं मम अन्यदपि वर्तते, परन्तु तत्रैव मया त्यक्तं. तद् भवतु राज्ञः इत्यावोचत्. इति अवोचत्. अग्रे राज्ञा चोरस्य निवासविलासादिकं पृच्छत्. चोरः किञ्चित् अपृच्छत्. चोरः किञ्चित् सन्देहकुलितः अभवत्. सपदि तस्य मनसि एकवारं दर्शयामि. महापुरुषाय गुरवे दत्तं वचनं वचनम् उद्बुद्धम्. अस्तु, यदि किञ्चित् सत्यमेव कथयिष्यामि इति मनसि निश्चित्य स राज्ञे स्वनिवासविलासादिकं सविस्तारमुक्त्वा अनुमतिं स्वीकृत्य गृहं गच्छत्. सम्यक्. पुनरेकवारं दर्शयामि. सर्वे सम्यक् पश्यन्तु. कुत्रचित् प्रश्नः अस्ति चेत् संकोचं विना पृच्छन्तु. महोदय, अत्र प्रथमवाक्ये राज्ञा इति कर्तृपदं तृतीयाविभक्त्याम् अस्ति खलु. अतः क्रियापदम् अपृच्छत् एव अस्ति. एतत् आत्मनेपदी नास्ति. किमर्थम्? उत्तमः प्रश्नः. राजा मनोजेन दोषः एव. चोरस्य निवासविलासादिकम् अपृष्टम् इति. राजा अपृच्छत् इति भवेत्. अत्र दोषः. राजा इत्येव भवेत्. राजा अपृच्छत्. अस्तु महोदय. उत्तमं. सूक्ष्मतया भवति पश्यति. उत्तमं. राजा. निवास नाम यत्र सः निवासं करोति. विलास नाम किं व्यवहारं करोति इति. तत्सर्वं पृष्टवान् राजा इति. Sir, can you please translate that sentence? Raja asks all the details. He asks the thief. Raja is now pretending to be another thief. So while pretending to be another thief, to the actual thief, he asks, where do you stay? What do you do? Who are your parents? Since when you are here? What all have you robbed till now? All the details he asks. So that creates a sense of doubt. It's almost like a police interrogation. So choraha kinchit sandeha pulitaha bhavat. So he started getting little doubts, this choraha. Then again he reminds himself, sapadi tasya manasi Mahapurushaya Gurave Dattam Vachanam Udbuddham. He remember immediately that what word he has given to his Guru. Then he says, Astu, whatever it is, let it may be. Satyam eva kathayishyami. I will tell the truth only. So then he tells everything to the other Chora. Raja, who is acting as Chora, takes his permission and goes to home. Okay, sir. Sir, the correction before you made, what was it, sir? And what you made the correction there? Ragna see, I'll show you. Apruchat is there here. Apruchat means kartari. Pruch dhatuhu, lang lakaraha, prathama purushaha ekavachanam. So it has to be prathama vibhakti. Raja apruchat. But instead of Raja apruchat, he has written Ragnya here. Tritiya vibhakti. Tritiya vibhakti will come only in karmani vakyam. Yeah. So then
Pratibha Bhagini caught this error. Say printing error or something. Raja Apruchat. Either we could have changed the Apruchat also, no sir? Yeah, or we should have done Rajnya Chorasya Nivasa Vilasadikam Apruchyata. Apruchyata iti like Avandata. Vandadatu Langlakar Prathama Purushah Ekavachanam. Avandata Avandetam Avandanta. महोदय एतत् क्षम्यताम् एतत् अपृच्छत शब्दस्य पृष्ठम् इति पृष्ठम् इति भवति वा? No. See, अत्र लङ्लकारः अस्ति चेत् तर्हि कर्मणि अपि लङ्लकारः एव भवेत्. अत्र पृष्ठवान् इति अस्ति चेत् तत्र पृष्ठम् इति शक्यते. If it is in lakara, in kartari, karmani also it has to be in lakara only. If it is pratyaya in karmani, like kritavan, then in kartari, in karmani we can say kritam. So we will pause here. Story is still there. We can do it in tomorrow's class. Tomorrow anyway from 2 to 3:30 we have our class. So I will just mark here that we have done till here. In tomorrow's class we will be able to finish this story. This story, where does it end? We have still 1 page, 2 page and 3 page. I'm sure all of us are waiting to know how does this story end. Whether Satyameva Vijayate, having told the truth, whether the thief will get caught or whether he'll get protected, we don't know. So we will see that. We'll continue in tomorrow's class. Did today's general reading with Pariya, did it help? एतत् बहु उत्तमम् आसीत् महोदय एतत् पाठनक्रमम्. What benefit? Yes, sir. Anyone? How did it benefit? ಅಂತ ಒಂದು ಅಂಶ ಆದ್ರೂ ಹೇಳ್ಬೇಕು. In what way did it benefit ಅಂತ ನಿಮ್ಗೆ? ಎಲ್ಲ ಆಯಾಮಗಳಲ್ಲೂ ಯೋಚನೆ ಮಾಡ್ತೀವಿ. ರೂಪಲಕ್ಷ್ಮಿ ಭಗಿನಿ. ಎಲ್ಲ ಆಯಾಮಗಳಲ್ಲೂ ಯೋಚನೆ ಮಾಡ್ತೀವಿ. ಇಲ್ಲಿ ನಮ್ಗೆ ಪದವಿಂಗಡಣೆ ಸಿಕ್ತು, ಸಂಧಿ ವಿಚಾರಗಳು ನೆಕ್ಸ್ಟ್ ಬರುವಂತ ಪಾಠಕ್ಕೂ ನೋಟ್ ಮಾಡ್ಕೊಳ್ಬಹುದು. ಅಂಡ್ ದೆನ್ ಲಕಾರಗಳು ಬೇರೆ ಬೇರೆದಿತ್ತು. ಅಂಡ್ ದೆನ್ ಕೆಲವೆಲ್ಲ ನೀವು ಇದನ್ನ ಹೇಳಿದ್ರಿ, ಲೈಕ್ ವಿವಿಧಾರ್ಥಗಳು. Okay. So we get to apply small things what we have learned everywhere. We got to apply it in one story. Good. Pratibha Bhagini. भवान् एकम् उत्तमविचारं स्पष्टतया स्पष्टम् अभवत्. एतत् अहम् इति शब्दस्य उपयोगं न कुर्वन्ति यदि महापुरुषः अस्ति चेत् पुरुषसन्निधौ अहं शब्दस्य उपयोगं न कुर्वन्ति, कर्मणि प्रयोगे एव सम्भाषणं कुर्वन्ति. किन्तु यदि इदानीं भगवद्गीतायाम् अर्जुनः अहं शब्दस्य प्रयोगं करोति, यद्यपि भगवान् कृष्णः, किन्तु तयोः मध्ये स्नेहभावः आसीत्. यतोहि अर्जुनस्य कृते कृष्णः प्रियं मित्रं, कृष्णस्य कृते अर्जुनः प्रियं मित्रं. यद्यपि भगवान् कृष्णः मानवः अर्जुनः, तत्र स्नेहभावात् अहं शब्दस्य प्रयोगः अपि श्रूयते. कदाचित् अहङ्कारः एव दर्शनीयः चेत् भक्तः अहं शब्दस्य प्रयोगं करोति, किन्तु यदा ज्येष्ठाः भवन्ति तदा कर्मणि प्रयोगः एव अस्माकं रक्षणम्. अस्तु, सत्यं महोदय. Anybody else wants to add? Otherwise we'll end the class. How did it benefit? Did it benefit, and if yes, in what way did it benefit you, Avanti? Sir, I got a lot of clarity because I think I'm the weakest of all of them. So I got a lot of clarity. So grammatically now, I'm able to sort of start making sentences. I think it has really helped me. So I'm getting clarity, main thing. The clarity is slowly, exposure. Grammar. Yeah. Thank you. Dhanyavada. कदाचित् एवं पाठ्यक्रमात्
बहिः अपि वयं पुस्तकानि पठामः, तदा अस्माकं श्रवणसंस्कारः पठनसंस्कारः च भवति। अस्तु, मङ्गलम् उक्त्वा अहं पाठं समापयामि। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः।